ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಎಷ್ಟೋ ವರ್ಷಗಳ ನಂತರ ಇಂತಹ ಗೌರಿ ಹಬ್ಬ ಬಂದಿದೆ. ಈ ದಿನ ತುಂಬ ವಿಶೇಷ ಹಾಗೂ ಅಪರೂಪದ್ದು. ಯಾಕಂದ್ರೆ ಇವತ್ತು ಗೌರಿ ಹಬ್ಬದ ದಿನ ವರಾಹ ಜಯಂತಿಯೂ ಬಂದಿದೆ. ಗೌರಿ ಹಬ್ಬ ಭಾದ್ರಪದ ಮಾಸದ ಶುಕ್ಲಪಕ್ಷದ ತದಿಗೆ ತಿಥಿಯಂದು ಬರ್ತದೆ. ಈ ದಿನ ಗೌರಿ ಮಾತೆ ತಮ್ಮ ಭಕ್ತರ ಮನೆಗೆ ವರದಾನ ಕೊಡ್ಲಿಕ್ಕೆ ಬರ್ತಾರೆ. ಅದರ ನಂತರದ ದಿನ ಅಂದ್ರೆ ಚತುರ್ಥಿಯ ದಿನ ಅವರ ಪುತ್ರರಾದ ಗಣೇಶ ದೇವರು ನಮ್ಮ ಮನೆಗೆ ಬಂದು ತಮ್ಮ ತಾಯಿಯನ್ನು ಪುನಃ ಕೈಲಾಸಕ್ಕೆ ಕರ್ಕೊಂಡು ಹೋಗ್ತಾರೆ ಅನ್ನುವ ನಂಬಿಕೆ ಇದೆ. ಇವತ್ತು ನಾವು ಗೌರಿ ತಾಯಿಯ ಒಂದು ಅಪರೂಪದ ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಈ ಮಂತ್ರ ಚಿಂತಾಮಣಿಯ ರೀತಿ ಕೆಲಸ ಮಾಡ್ತದೆ. ಚಿಂತಾಮಣಿ ನಾವು ಯೋಚಿಸಿದ್ದನ್ನೆಲ್ಲ ಕೊಡುವ ಮಣಿ. ಅದೇ ರೀತಿ ಇಂದು ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಬೆಳಿಗ್ಗೆ 108 ಬಾರಿ ಹಾಗೂ ಸಂಜೆ 108 ಬಾರಿ ಕೇಳಿದ್ರೆ ನಾವು ಯೋಚಿಸಿದ ಫಲ ಅಂದ್ರೆ ಇಷ್ಟಪಟ್ಟದ್ದೆಲ್ಲ ಅತಿ ಶೀಘ್ರದಲ್ಲಿ ಸಿಗ್ತದೆ. ಪತಿಯ ಆಯುಷ್ಯ ವೃದ್ಧಿಯಾಗ್ತದೆ, ದೀರ್ಘ ಸುಮಂಗಲಿ ಭಾಗ್ಯ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ, ಮಾನಸಿಕ ಶಕ್ತಿ ಹೆಚ್ಚಾಗ್ತದೆ, ರಕ್ಷಣೆ ಸಿಗ್ತದೆ ಮತ್ತು ಮನೆಯಲ್ಲಿ ಧನಧಾನ್ಯ ಸುಖ ಸಮೃದ್ಧಿ ನೆಲೆಸ್ತದೆ. ಈ ಮಂತ್ರ 90% ಜನರಿಗೆ ಗೊತ್ತಿಲ್ಲ. ಇವತ್ತು ಗೌರಿ ತಾಯಿಯ ಪೂಜೆ ಮಾಡುವ ಸಮಯ ಬೆಳಿಗ್ಗೆ 5:32ರಿಂದ 8:01 ಮಧ್ಯದ ಸಮಯ. ಇವತ್ತು ಗೌರಿ ತಾಯಿಗೆ ಪೂಜೆ ಮಾಡಿ. ಗೌರಿ ತಾಯಿಯ ಮೂರ್ತಿ ಅಥವಾ ಫೋಟೋ ನಿಮ್ಮ ಬಳಿ ಇಲ್ಲದಿದ್ರೆ ಶಿವಪಾರ್ವತಿ ದೇವರ ಫೋಟೋಗೆ ಪೂಜೆ ಮಾಡಿ. ತಾಯಿಗೆ ಮಲ್ಲಿಗೆ ಹೂವು ತುಂಬಾ ಇಷ್ಟ, ಹಾಗಾಗಿ ಇವತ್ತು ತಾಯಿಗೆ ಮಲ್ಲಿಗೆ ಹೂವನ್ನೇ ಇಡಿ. ತಪ್ಪದೆ ಇವತ್ತು ತಾಯಿಗೆ ಗಂಧ, ಅರಶಿನ ಹಾಗೂ ಕುಂಕುಮವನ್ನು ಹಚ್ಚಿ ಮತ್ತು ತುಪ್ಪದ ದೀಪವನ್ನೇ ಹಚ್ಚಿ. ನಂತರ ಅಗರಬತ್ತಿ ಹಚ್ಚಿ ತುಪ್ಪದ ಆರತಿಯನ್ನೇ ಮಾಡಿ. ನೈವೇದ್ಯಕ್ಕೆ ಇವತ್ತು ಅಕ್ಕಿ ಪಾಯಸವನ್ನು ಅರ್ಪಿಸಿ. ಯಾಕಂದ್ರೆ ಲಲಿತಾ ಸಹಸ್ರನಾಮದಲ್ಲಿ ತಾಯಿಯನ್ನು ಪಾಯಸಾನ್ನ ಪ್ರಿಯ ಎಂದು ಕರೆದಿದ್ದಾರೆ. ಪಾಯಸಾನ್ನ ಅಂದ್ರೆ ಅಕ್ಕಿಯಿಂದ ಮಾಡಿದ ಪಾಯಸ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಡಾಕ್ಟರ್ ಸರ್ವೇಪಳ್ಳಿ ರಾಧಾಕೃಷ್ಣ ಅವರು ಭಾರತದ ಎಷ್ಟನೇ ರಾಷ್ಟ್ರಪತಿಯಾಗಿದ್ದರು ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಬಿ, 2ನೇ ರಾಷ್ಟ್ರಪತಿಯಾಗಿದ್ದರು. ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಧರ್ಮಪ್ರಕಾಶ್ ಆರ್. ಧರ್ಮಪ್ರಕಾಶ್ ಅವರೇ, ಇವತ್ತು ಈ ಮಂತ್ರವನ್ನು ತಪ್ಪದೆ 108 ಬಾರಿ ಕೇಳಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಗೌರಿ ಹಬ್ಬದ ಇನ್ನೊಂದು ಹೆಸರೇನು? ಎ, ಗೌರಿ ಬಿದಿಗೆ, ಬಿ, ಗೌರಿ ತೃತೀಯ, ಸಿ, ಗೌರಿ ಚತುರ್ಥಿ, ಡಿ, ಗೌರಿ ಪಂಚಮಿ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಚಿಂತಾಮಣಿ ಗೌರಿ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ 108 ಬಾರಿ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಜೈ ಗೌರಿ ಮಾತೆ ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನೋ ಆಪ್ಷನ್ ಅನ್ನು ಸಿಲೆಕ್ಟ್ ಮಾಡಿ. ಚಿಂತಾಮಣಿಗ್ರಹ ವರಾಂಚಿತ ಶಕ್ತಿ ಚಕ್ರ ರಕ್ಷಾಕರಂ ಕಲಿತ ಕುಂಕುಮ ರಕ್ತವರ್ಣಂ ಸೌಂದರ್ಯ ರಾಶಿವಪುಷಂ ದಶವರ್ಷದೇಶಂ ವಂದೇ ಕುಮಾರ ಮದನೇಶ್ವರ ಮಿಂದುಮೌಲಿಂ. ಚಿಂತಾಮಣಿಗ್ರಹ ವರಾಂಚಿತ ಶಕ್ತಿ ಚಕ್ರ ರಕ್ಷಾಕರಂ ಕಲಿತ ಕುಂಕುಮ ರಕ್ತವರ್ಣಂ ಸೌಂದರ್ಯ ರಾಶಿವಪುಷಂ ದಶವರ್ಷದೇಶಂ ವಂದೇ ಕುಮಾರ ಮದನೇಶ್ವರ ಮಿಂದುಮೌಲಿಂ. ಚಿಂತಾಮಣಿಗ್ರಹ ವರಾಂಚಿತ ಶಕ್ತಿ ಚಕ್ರ ರಕ್ಷಾಕರಂ ಕಲಿತ ಕುಂಕುಮ ರಕ್ತವರ್ಣಂ ಸೌಂದರ್ಯ ರಾಶಿವಪುಷಂ ದಶವರ್ಷದೇಶಂ ವಂದೇ ಕುಮಾರ ಮದನೇಶ್ವರ ಮಿಂದುಮೌಲಿಂ. ಚಿಂತಾಮಣಿಗ್ರಹ ವರಾಂಚಿತ ಶಕ್ತಿ ಚಕ್ರ ರಕ್ಷಾಕರಂ ಕಲಿತ ಕುಂಕುಮ ರಕ್ತವರ್ಣಂ ಸೌಂದರ್ಯ ರಾಶಿವಪುಷಂ ದಶವರ್ಷದೇಶಂ ವಂದೇ ಕುಮಾರ ಮದನೇಶ್ವರ ಮಿಂದುಮೌಲಿಂ. ಚಿಂತಾಮಣಿಗ್ರಹ ವರಾಂಚಿತ ಶಕ್ತಿ ಚಕ್ರ ರಕ್ಷಾಕರಂ ಕಲಿತ ಕುಂಕುಮ ರಕ್ತವರ್ಣಂ ಸೌಂದರ್ಯ ರಾಶಿವಪುಷಂ ದಶವರ್ಷದೇಶಂ ವಂದೇ ಕುಮಾರ ಮದನೇಶ್ವರ ಮಿಂದುಮೌಲಿಂ. ಚಿಂತಾಮಣಿಗ್ರಹ ವರಾಂಚಿತ ಶಕ್ತಿ ಚಕ್ರ ರಕ್ಷಾಕರಂ ಕಲಿತ ಕುಂಕುಮ ರಕ್ತವರ್ಣಂ ಸೌಂದರ್ಯ ರಾಶಿವಪುಷಂ ದಶವರ್ಷದೇಶಂ ವಂದೇ ಕುಮಾರ ಮದನೇಶ್ವರ ಮಿಂದುಮೌಲಿಂ. ಚಿಂತಾಮಣಿಗ್ರಹ ವರಾಂಚಿತ ಶಕ್ತಿ ಚಕ್ರ ರಕ್ಷಾಕರಂ ಕಲಿತ ಕುಂಕುಮ ರಕ್ತವರ್ಣಂ. सौन्दर्यराशिवपुषं दशवर्षदेशं वन्दे कुमारमदनेश्वरमिन्दुमौलिम्। चिन्तामणिग्रहवराञ्चितशक्तिचक्ररक्षाकरं कलितकुङ्कुमरक्तवर्णम्। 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 सौन्दर्यराशिवपुषं दशवर्षदेशं वन्दे कुमारमदनेश्वरमिन्दुमौलिम्।